वेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुताङ्पतिः मनोबुद्धिरहङ्कार कामाद्रिक्रोधनाशनाः कामदेवः कामपालः कामङ्गः कामवल्लभः शत्रुनाशी कृपासिन्धुर्कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बालवृद्धस्तनूरूपो विश्वकर्मा बलो बलः अनेकमूर्तिः सततं सत्यवादी सतङ्गतिः लोकब्रह्मा बृहद्ब्रह्मा स्थूलब्रह्मा सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतस्य भूपतिः दुर्गपालः क्षेत्रनाथो रतीशो रतिनायकः बलि विश्वो बलाचारी बलदो बलि वामनः दरहासः शरच्चन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमापाश्च स्वाहाकारः स्वधाकारः मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथो